ॐ शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। हरिः ॐ। ध्यानम् पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रम् राधा सहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं प्रथमं दशकम्। श्रीभगवन्महिमानुवर्णनम्। सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे अन्तभाग्यञ्जनानाम्। एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनम् गुरुपवनपुराधीशमेवाश्रयामः। सत्वं यत्तद्य पराभ्यामपरिकलनतो निर्मलन्तेन तावत् भूतैर्भूतेन्द्रियैस्ते पुरिति बहुशः श्रूयते व्यासवाक्यम्। तत्स्वच्छद्वाद्यदच्छादितपरसुखजिद्गर्भनिर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते। निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निलीनानेकमुक्तावलि सुभगतमे निर्मल ब्रह्म सिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कला स्वेव भूमन्। निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा वधासि तत् सत्त्वं धृत्वा दधासि स्वमहिम विभवा कुण्ठवैकुण्ठरूपम्। तत्ते प्रत्यग्रधाराधरललितकला यावली केलिकारम् लावण्यस्यैकसारम् सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मी निःशङ्कलीला निलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ। कष्टाते सृष्टिचेष्टा बहुतर भवखेदावहा जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैवमद्याभिजाने। नो चेत् जीवः कथं वा मधुरतरमिदं तत्त्वपुश्चिद्रसाग्रम् नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधां बोधिपूरे रमेरन्।
नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानभ्यर्तान् कामानजस्रम् वितरति परमानन्दसान्द्राङ्गतिं च इत्थन्निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रन्तं शक्रवाटी द्रुममभिलषति व्यर्थमत्युव्रजोऽयम् कारुण्यात् काममन्यन् ददति खलु परे स्वात्मदस्त्वौ विशेषात् ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः त्वञ्चात्मा रामये वेद्यतुलगुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसि न क्वापि ते सङ्गवार्ता तद्वातागारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये भगवन्महिमानवर्णनं नाम प्रथमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ द्वितीयं दशकं श्रीभगवद्रूपवर्णनम् सूर्यस्पर्धिकिरीटमूर्ध्वतिलकप्रोद्भासि पालान्तरम् कारुण्याकुलनेत्रमाग्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगम् कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपौ वनमाल्यहारपटलश्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कुत श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदाम् मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्तादृक्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरण्णास्ते स्वभक्तेष्वपि तेनास्या बत कष्टमच्युत विभो त्वद्रूपमानोज्ञकप्रेमस्थैर्यमयाद चापलबलाच्चापल्यवार्तोदभूत् लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्तिरेत् यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वद्ध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा एवं भूतमनोज्ञता नवसुधा निष्यन्द सन्दोहनम् त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैरानन्दमूर्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगस्य योगद्वयात् कर्मज्ञानमयाद् भृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका
भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमा वल्लभा निष्कामन्यतः स्वधर्मचरणं यत्कर्म योगाभिधम् तद्दूरेत्य फलै यदौपनिषदज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मक भक्तिरेव सततं स्वादीयसे श्रेयसी अत्यायासकराणि कर्मपटलानि आचर्य निर्यन्मलाः बोधे भक्तिपथे तवाप्युचितता मायान्ति किं तावता क्लिष्ट्वा तर्कपथे परन्तव वपुर्ब्रह्माख्यमन्ये पुनः चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्यय विभो न सैवास्तु मे त्वत्पदप्रेम प्रौढिरसार्द्रता धृततरं वातालयाधीश्वरा इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनन्नाम द्वितीयं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगतः सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवा रसभरेऽप्यनासक्तं चित्तं भवति भत विष्णो हृदयां भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहङ्गायं भुभचर विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यन्तनुभृताम् मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोकेऽस्मिन्न निशमे मयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयः भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्ति शस्वैरं सततपरिनिर्भातपरचित् सदानन्दाद्वैतः प्रसरमरिमग्नाः किमपरम् भवद्भक्तिस्पीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघन्न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिस्तव च वचनन्नैगमवचः भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत्प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेद् अखिल परितापप्रशमनी पुनश्चान्ते स्वान्ते विमल परिबोधो मयं दयमिलन् महानन्दाद्वैतन् दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मन् धृतरसम् भवत्क्षेत्रप्राप्तौ कथमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथ ते पादतुलसी परिघ्राणे घ्राणम् श्रवणमपि ते चारुचरिते प्रभूता दिव्याधिप्रसभचलिते ब्रह्मामकहृति त्वदीयन्तद्रूपं परमसुखचिद्रूपमुदीयात्
उदञ्चद्रोमाञ्चो गलित बहुहर्षाश्रुनिवहः यथा विस्मर्यासन् दुरुपशमपीडा परिभवान् मरुद्गेहादीश त्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरद गदभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुर्मङ्कं सदमन किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीयात् अहं तावद्देव प्रलपितः पुरः क्लुप्ते पादे वरद तव नेष्यामि दिवसान् यथा शक्ति व्यक्तन्नदिनुति निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टयाशु तव तुष्टिमाप्नुयाम् ब्रह्मचर्य दृढतादिभिर्यमैराप्नवादिनियमैश्च भाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयाधतापहृत्य स्महे भवदुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतः धारयेम दिशणां मुहुर्मुहुः तेन भक्तिरसमन्तराद्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः स्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाशयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन् मधुरता हृतात्मनाम् सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि देव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् इत्थमभ्यसन निर्भलोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् तत्समाधिविजये यः पुनर्मङ्क्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्यजशुषुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकी मूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलरक्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोतमहरालये यदा शेषवक्त्रदहनोष्मनाद्यते ईयते भवदुपाश्रयस्तदा वेदसः पदमतः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलययेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षितिपयो महो निलद्यो महत्प्रकृतिः सप्तकावृतिः
तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अच्छिरादिगतिमीदृशी व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ पंचमं दशकं विराट पुरुषोत्पत्तिवर्णनम् व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक्-प्राकृतप्रक्षये मायायान् गुणसाम्यरुद्धविकृतौ वैयागतायान् न मृत्युश्च तदावृमृतं च समभून्नान्हो न रात्रे स्थितिः त्वमशिष्यताः किल परानन्दप्रकाशात्मना कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यविभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनता माययुः तेषान्नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपरार्धकालविगता वीक्षांसि सृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्याः सहायक्रियाम् माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहन् तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमा त्रिविधतामासाद्य वैकारिकः भूयस्तैजसतामसाविति भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्यस्विनः वह्नीन्द्राच्युतमित्रकान् विधुविधि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहं कृतिमिलच्चत् लच्चित्ताख्यमृत्यन्वितं तच्चान्तःकरणं विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामस् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद् व्योम ततः सज्जित विभो स्पर्शन् ततो मारुतम् तस्माद्रूपमतो महोत च रसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनादाद्याद्य धर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् ये ते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक् नोषे कुर्भुवनाण्डनिर्मितविधौ देवैरमीभिस्तदा
त्वन्नानाविधसूक्तिभिन्नुतगुणस्त्वत्त्वान्यमौन्या विशन् चेष्टाशक्तिमुदीर्यतान् घटयन् हैरण्यमण्डव्यथाः अण्डन्तः खलु पूर्वसृष्टसलिले तिष्ठत् सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपौ विराडाः वयम् साहस्रैः करपादमूर्धनिवहैर्निःशेष जीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमान् त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्तिवर्णनम् पञ्चमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ षष्ठमं दशकम् विराट् देहस्य जगदात्मत्ववर्णनम्। एवं चतुर्दश जगन्मयतान्गतस्य पातालमीश तव पादतलौ वदन्ति पादोद्वदेशमपि देवरसातलन्ते उल्फद्वयन् खलु महातलमद्भुतात्मन् जङ्घे च तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे शोणीतलं जगनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनास्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम्। एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धवपुषे भगवन्नमस्ते। त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशव गणास्तव केशपाशाः उल्लासि चिल्लियुगलन् द्रुहिणस्य गेहम् पक्ष्मानि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्ष मोक्षः कर्णौ दिशोऽश्वियुगलन् तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोष्टौ तारागणाश्च दशनाश्च दंष्ट्रा मायाविलास हसितं स्वसितं समीरः जिह्वा जलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुखरन्ध्रमग्निः देवा भुजास्तनयुगन् तव धर्मदेवः पृष्टन् त्वधर्म इह देव मनस्सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहा वसनन्तु ते सन्ध्ये क्षेपः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणः पदयोर्नखास्ते अस्त्युष्ट्रसैन्धवमुखागमनन्तु कालः विप्रादिवन्न भवनौ वदनाब्जबाहु चारुरुयुग्मचरणं करुणाम्बुधे ते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोम जीयादिदौ वपुरनिर्वचनीयमीशा ईदृग्जगन्मय वपुस्तव कर्मभाजा कर्मावसान समये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराट् देहस्य जगदात्मत्ववर्णनं नाम षष्ठमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ सप्तमं दशकम्
हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकम् यो भूस्फीतरजो विकारविकसन्नानासि शिक्षारसः सोऽयौ विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावत्त्वं जगदां पते तपतपेत्येवं हि वैहायसीं वाणीमेनमशिश्रवश्रुतिसुखां पूर्वं तपः प्रेरणाम् कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष किमप्यनीक्षितवता वाक्यार्थमत्पश्यता दिव्यौ वर्षसहस्रमात्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमनिश्यामा वदा तत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमालयाः भक्तिप्राप्त तथा विधोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिथा शान्तरा त्वत्पादाम्बुजसौरभैककुतुका लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितम् भास्वत्कोटिलसत्किरीटकटकाद्या कल्पदीप्राकृति श्रीवत्साङ्कितमात्तकौस्तुभमणिच्छायारुणं कारणम् विश्वेशान्तव रूपमैक्षत विधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रन्दिशाम् आवृण्वानमुदारमन्दहसितस्य राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजा मण्डलम् स्रष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्भृत सम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशौ वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैत भवत्स्वरूप परमित्याचष्टतं त्वां भजे आताम्रे चरणे विनम्रमथतं हस्ते हस्ते हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभास्य गिरं प्रतोस्य नितरान् तच्चित्तगूढः स्वयं सृष्टौ तं समुदैर्यस्य भगवन्नुल्लासयोल्लाघताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति
सप्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च। एवं तावत् प्राकृतप्रक्षयान्ते ब्रह्मे कल्पे ह्यादिमे लब्धजन्मा। ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम्। सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुन् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय। निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम्। अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात्। प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः। पञ्चाशदब्धमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ। तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान्। दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलील्ये। जगन्ति चत्वजठरं समीयुः तदेदमेकार्णवमास विश्वम्। तवैव वेशे फणिराजिशेषे जलैकशेषे भुवनेश्मशेषे। आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा। कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलादौ। त्वया प्रसुप्तं परिसुप्तशक्तिं व्रजेन तत्राखिल जीवधाम्ना। चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये। कालाख्यशक्तिः प्रथमप्रबुद्धा प्रबोधयत्वां किल विश्वनाथः। विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान्। तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददात दृष्टिम्। ततस्त्वदीयादैनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम्। निलीन निःशेष पदार्थमाला संक्षेपरूपं मुकुलायमानम्। तदेतदम्भोरुहकुड्मलन्ते कलेबरातोय पथे प्ररूढम्। बहिर्निरीतं परितस्फुरद्भिः स्वधामभिर्ध्वान्तमलन्यकृन्तत्। सम्पुल्लपत्रे नितराविचित्रे तस्मिन् भवद्वीर्यधृते सरोजे। सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिल वेदराशिः। अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापित पद्मयोनिः। अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णो। इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ नवमं दशकं जगत्सृष्टिवर्णनम्।
स्थितस्त कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा सुदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वदनतामगाद्विकसदष्टदृष्ट्यम्बुजाम् महार्णवविभूषितं कमलमेव तत्केवलम् विलोक्य तदुपाश्रयन् तव तनुन्तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राद्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनन्न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिशन्न एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धोलसत्प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा यचष्ट परितुष्टदीर्भुजगभोगभागाश्रयम् किरीटमकुटोल्लसत्कटकहारकेयूरयुङ्मणिस्फुरितमेखलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभङ्गलतलोल्लसत्कौस्तुभम् वपुस्तयदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शितः प्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशोः कुरुष्वदियमाशु मे भुवन निर्मितौ कर्मठाम् इति रुहिणवह्नितस्वगुणबंहिमा पाहि माम् लभस्व भुवनत्रयी रचन लक्षतामक्षताम् गृहाणमदनग्रहं कुरु तपश्च भूयो विधे भवत्वखिल साधनी मयि च भक्तिरत्युत्कटेत्युदीर्य गिरमा ददामुदित चेतसौ वेदसम् शतं कृतः तपास्ततः स खलु दिव्य संवत्सरान् अवाप्य च तपोबलम् अतिबलं च पूर्वाधिकम् उदीक्ष्य किल सकम्पितं पयसि पङ्कजौ वायुना भवद्बल विजृम्भितः पवनपाथसी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजा निर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मान् गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनन्नाम नवमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धितबलोतद्भवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान् स्तास्नोनि भूर्भमयानि तथा तिरश्चां जातिं मनुष्यनिवहानपि देवभेदान् नित्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां स सृष्ट्वा
उद्दामतामस पदार्थ विधान दूनः तेने त्वदीय चरण स्मरणौ विशुद्ध्यै तावत् ससज्ज मनसा सनकं सनन्दं भूयत् सनातन मुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवानीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्या भ्रूमध्यतो जनिमृडो भवदेकदेशः देशः नामानि मे कुरु पदानि च विरिञ्चेत्यादौ रुरोद किल तेन स रुद्रनामा एकादशाह्ययतया च विभिन्नरूपं रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घ सम्पूर्यमान भुवनत्रयभीतचेताः मा प्रजासृजतपश्चर मङ्गलायेत्याचष्टतं कमलभूर्भवदीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरः कृतिमन्मुनिः पुलः पुलस्त्यः अङ्गादजायत भृगश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नत कर्दमञ्च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्ष मुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराण निवहानपि सर्वविद्याः कुर्वन्निजानन गणात् चतुराननोऽसौ पित्पुत्रेषु तेषु विनिधाय ससर्गरुद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयं स्वम् गोविन्दमारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनन्नाम दशमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनम् जय विजयशापवर्णनम् हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्याः सनकादयस्ते भवद्विलोकाय विकुण्ठलोकम् प्रपेदिरे मारुतमन्दिरेश मनोज्ञनं श्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनविविक्षून् वास्तौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोऽस्त्विति नेमतुस्तान् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोऽस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयं स्थानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान्
अनन्यनाथावत पार्षदौ तौ संरम्भयोगेन भवस्त्रिभिर्माम् उपेतमित्यात्तकृपण्यगाधीः त्वदीयभृत्यावत काश्यपात्तौ सुरारिवीरावुदितौ दितौ द्वौ सन्ध्या समुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् वृषाण्यरुन्दान् निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियाङ्क्ष्मां सलिले निमज्य चचार गर्वाद्विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेशयं स्वां भक्तैकदृश्यस्य कृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश इति श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च स्वायंभुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा दुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगौ व्यचिन्तीत् आहा विभो जलमहन्यपि वं पुरस्ताद् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भथस्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरता विधिरगात् सहसूनुभिः स्वैः कोसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेद जितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगच्चितघोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुगुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणद्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुखघोरगोणः तूर्णप्रदीर्णजलदः परिपूर्णदक्ष्णा स्तोत्रोन्मुनीन् शिशिरयन्नवतेरितत्वम् अन्तर्जलन् तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीम् अगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूटकिटिर्विभो त्वम् आपातु गानविगणय्य सुरारिखेटान् दंष्ट्राकुरेण वसुधा मददा सलीलम्
अभ्युत्तरन्नतधरान्दसनाग्रलग्नमुस्ताङ्कुराङ्कितयुवादि कपीवरात्मा उद्धूत घोर सलिलाज्जलधेरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनम् भूम्युद्धरणवर्णनं चेति द्वादशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ त्रयोदशं दशकम् हिरण्याक्षवधवर्णनम्। हिरण्याक्षं तावद्वरद भवदन्वेषण परम् चरन्तं सांवर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारद मुनिः शनैरुचे नन्दन् धनुजमपि निन्दं स्तव बलम् समायावि विष्णुर्हरति भवदीया वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः न दन्क्वासौ क्वासाविति स मुनिना दर्शितपतः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तन् इति सुतमवज्ञाय भगवन् महीन्द्रिष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुक्तामृतविधौ ददापानौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटघटरवोत्कृष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे द्रुतममुं निरुन्ध्या सन्ध्या तव प्रथममिति धात्रा जगदिशे तदोन्मत्ते तस्मिन् स्तव खलु कदा यान्दिति भुवः गदाघाताद् भूमौ झटिति पतितायामः भोः मृदस्मेरास्त्यस्त्वं दनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि ददानोरुचिषे ततः शूलङ्कालप्रतिमरुषिव दैत्ये विसृजति त्वयिच्छिन्दद्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुदं स्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कनलवनिपातेन विधुते ततोपमाया चक्रे विततघनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरं स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपातप्रमथितः गलद्रक्तो वक्त्रादपददृशिभिश्लाघितहतिः तदा त्वामुत्तामप्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छन्दो रोमश्वपि कुशगणश्चक्षुषि घृतम् चतुर्होतारोन्ध्रौ सृगपि वदने चोदरगिडा ग्रहाजिह्वायान्ते परपुरुषकर्णे च तमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्यामूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुकरसविहारी मधुरिपो
निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ चतुर्थं दशकं कपिलोपाख्यानम्। समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनम् चरितन्ते कथयन् सुखं विनाय समये खलु तत्र कर्दमाख्यः गृहिणच्छाय भवस्तदीयवाचा द्रुतसर्गरसो निसर्गरम्यम् भगवं स्वामयुतं समाशिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलि सरोजपाणिपद्मं हसितोल्लसिताननौ विभो त्वं वपुराविष्पुरुषे स्म कर्दमाया स्तुवते पुलकावृताय तस्मै मनुपुत्रीन्दयितान्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात्कर्दममागति प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा यहरद्देवपतेषु देवहूत्या शतवर्षमतव्यतीत्यसोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ तेव देवहूत्यां कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि माङ्गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ पंचदशं दशकं कपिलोपदेशः। मतिरिह गुणसक्ता बन्धकृत्येष्वसक्ता त्वमृतकृदु परुन्धे भक्तियोगस्तु शक्तिम् महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणौघैर्नाड्यते पुरुषोऽयम् यदि तु सचति तस्यान् तद्गुणाः सम्भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै न्यगादीः विमलमतिरुपात्तैरासनाद्यैर्मदङ्गम्
गरुड समधिरूढं दिव्यभूषायुधाङ्कं रुचितुलितमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यै जगादीः मम गुणगणलीला कर्णनैकीर्तनाद्यैः मयि सुरसरिदोघ प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै जगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बम् प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्य भक्तः कपिलतनुरिति त्वं देवहूत्यै जगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै जगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाध्वोपगामी मयि निहितमकामं कर्म तु दक्पतार्थं कपिलतनुरिति त्वं देवहूत्यै जगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्यन् त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्याम् परम किमु बहुक्या त्वत्पदाम्भोज भक्तिं सकल भय विनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपातत्स्व भक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशं नाम पंचदशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ सप्तदशं दशकं ध्रुवचरितवर्णनम् उत्तानपादनृपतेर्मनुनन्दनस्य अथ षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च दक्षो विरिञ्च तनयोथ मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वधाञ्च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी शुशुभे भवन्तं नारायणं नरसकं महितानुभावम् यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुन्मुनुः सुरौघाः दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यैः पर्याय निर्मित तपः समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बादरिकाश्रमबध्यवात्सीः शक्रोऽथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिपृतं परजिघायमारम् कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्वयात जगदे मृदुहासभाजा भीत्यालमङ्गज वसन्तसुराङ्गनावः मन्मानसन्त्विह जुषध्वमिति ब्रुवाणः त्वं विस्मयेन परितस्तुवतामतैषां
प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मगनादयस्ते त्वद्दासिका परिमलैः किलमोहमापुः दत्तान् त्वया च जगृहुस्त्रपयैर्सर्वस्वर्वासि गर्भशमनीं पुनरुर्वशीन्ताम् दृष्टोर्वशेन तव कथां च निशम्य शक्रः पर्याकुलो जनिभवन् महिमावमर्षात् एवं प्रशान्तरमणीयतरावतारात् तत्तोऽधिको वरद कृष्ण तनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजोन्दः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव शर्वम् यज्ञे च वैरपुषुने स्वसुतावयमानीत् वृद्धेशमर्दितमकः स तु कृत्तशीर्षः देवप्रसादितः रहादात लब्धजीवः त्वत्पूरितः क्रतुवरः पुनरापशान्तिम् सत्वं प्रशान्तिकर पाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतारवर्णनम् दक्षयागवर्णनं चेति षोडशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तदशं दशकं ध्रुवचरितवर्णनम् उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिन्नितरामभीष्टा अन्या सुनीतिरिति भक्तरणादृता सा त्यामेव नित्यमगतिः शरणं गताभूत् अंके पितुः सुरुचिपुत्रकमुत्तमन्तम् दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुस्यन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बाम् सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंसा आकन्यसोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्ट नारद निवेदित मन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदयेन गरिङ्गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ बालस्त्वदर्पितमनः प्रतिवर्धितेन निन्ये कठोर तपसा किल पञ्चमासान् तावत् तपोबलनिरुच्छ्वसिते दिगन्ते देवार्पितस्त्वमुदयस्त्वरुणाद्रचेताः देवार्पितस्त्वमुदयत्करुणाद्रचेताः त्वद्रूपचिद्रसनिलीनमतेः पुरस्तात् आविर्बभूवितः विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितन्तं दृग्भ्यान्निमग्नमिव रूपरसायने ते तुष्टुषमानमवगम्य कपोलदेशे संस्पृष्टवानसि दरेण तथा दरेण तावद्विबोधविमलं प्रणुवन्तमेनम् आभाषतस्त्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्यूचिषित्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैस्य युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्न हृदयाद् धनदादुपेतात्
त्वद्भक्तिमेव सुदृढामवृणोऽन्व महात्मा अन्ते भवत्पुरुषनीतविमानयातः मात्रा समन्ध्रुवपदे मुदितोऽयमास्ते एवं सभृतजन्पालनलोलधिस्त्वं वातालयाधिपनिरुन्धि ममामयौघान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनन्नाम सप्तदशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ अष्टादशं दशकं ऋतुचरितवर्णनम्। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नाम तद्दोषव्यतितमतिः स राजवर्यः त्वत्पादे निहितमनावनङ्गतोऽभूत्। आपोऽपि क्षितितलपालनाय वेनः पौराद्युरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान् व्ययन्यरौत्सीत्। सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात्फलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघ्रे परिमथितादथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्याताः पितुरिति तापसोपदिष्टैः सूताद्यैः परिणुत भावि भूरि वीर्यः वेनाट्या कबलित सम्पदन्धरित्रीम् आक्रान्तान् निज धनुषा समामकार्षीः भूयस्तान् निजकुलमुख्यवत्सयुक्तैः दैवाद्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मधुदुहस्त्वम् आत्मानैयजति मकस्त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुष्यतमख एत्यनीच वेषः कृत्वा तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरितिवाजिनं हरन्तं वह्नौतं मुनिवरमण्डले जुगूषौ वृन्दाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपि मैक्षता स्वयं स्वम् तद्दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते वीतपदः कदापि विदेव सत्रस्तं मुनिनिवहं हितानि शंसन् ऐक्षिष्टः सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं ददानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृतुवपुरेश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीये ऋतुचरितवर्णनन्नाम अष्टादशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ एकोनविंशं दशकं प्राचेतसकथानुवर्णनम् पृथोस्तु नप्ता पृथुधर्मकर्मटः प्राचीन बर्हिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतससुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः शुश्रूषा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम्
तदा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशत् भक्ततमस्तवस्तवम् स्तवन् जपन्तस्तममी जलान्तरे भवन्तमासे विशतायुतं समाः भवत्सुखास्वादरसादमीश्रियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषामतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारदः प्रदर्शितात्मा भवदात्मताययौ कृपाबलेनैव पुरः परप्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रचेतसान्तावदया च तामपि त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तान् तनयां महीरुहां तया रमध्वन् दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यति तिन्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमश्च दत्तान् तनयामवाप्यताम् त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविधः त्वमीश वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ विंशतितमं दशकं ऋषभयोगीश्वरचरितवर्णनम् प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेध्रराजादुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्म अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमध्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्यां त्वमंशतो भूर्षभाभिधानः अलोकसामान्यगुणप्रभावप्रभाविताशेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदन्ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् स्ववर्षणस्मिन् जनाभवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेनद्व्यददासु वर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अथो वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतन्तनूजान् येषां क्षितीशो भरतोऽग्रजन्म न वा भवन् योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्राः तपोबलात् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽत मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गं स्वयं गतः पारमहंस्य वृत्तिम् अधा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः
विकारहीनो विचचार कृत्स्नाम् महीनात्मरसाभिलीनः शयोव्रतङ्गो मृगकाकचर्यां चिरन् चरन्नाप्यपरं स्वरूपम् दवाहृताङ्गः पुटकाचले त्वं तापान् ममापाकुरुवातनाथ इति श्रीमन्नारायणीये वृषभयोगीश्वरचरितवर्णनं नाम विंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ एकविंशतितमं दशकं जम्बूद्वीपादिषु भगवदुपासनाप्रकारवर्णनम् मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानम् सङ्कर्षणात्मकमधीश्वर संश्रये त्वाम् भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणम् ध्यायामि देवहयशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदन् नरहरिं भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनि केतुमाले लीला विशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमानम् तस्याः प्रियाय धृतकामतनुं भजे त्वाम् रम्ये उदीचि खलु रम्यकणाम्नि वर्षे तत्वर्षनाथमनुवर्य सपर्यमानम् भक्तैकवत्सलममत्सरहृत्सुभान्तम् मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हिरण्मयसमाह्वयमुत्तराहम् आसीनमद्रिधृतिकर्मटकामठाङ्गम् संसेवते पितृगणप्रवरोर्यमायम् तं त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु पुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राग्रगृष्टघनपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसकः परिपाहि भूमन् लाक्षेकरूपमयि शाल्मलयुन्दुरूपम् द्वीपे भजन्ति कुशनामनिवह्निरूपम् क्रौञ्चेम्बुरूपमथि क्रौञ्चेम्बुरूपमथ वायुभयं च शाके त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च उच्चादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धिनरकं मम सिन्धुशायिन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षम् नीलाम्बरन्धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासनाप्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।
अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमी गुरोर्गिराकाननमेत्य दृष्टवान् सुदृष्टशीलाङ्कुलटां मदाकुलाम्। स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः दधौ पवन्नाम युते सुते रतिम्। समृत्युकाले यमराज किङ्करान् भयङ्करां स्त्रीनभिलक्षयन् भिया पुरामनाक्त्वत्स्मृतिवासना बलात् जुहाव नारायण नामकं सुतम्। दुराशयस्यापि तदात्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः। अमुञ्च सम्पाश्य विकर्षतो भटान् विमुञ्चतेत्यारुरुदुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलन्यवेदयन्। भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे। श्रुतिस्मृतिर्भ्यः विहिता व्रतादयः पुनन्ति पापन्न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति द्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे। अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे। नृणाम बुद्ध्यापि मुकुन्द कीर्तनम् दहत्य गौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधन् गदान् इति प्रभो त्वत्पुरुषा बभाषिरे। इति ऋतैर्याम्य भटैरपाश्रुते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करा वेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यानशिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतुपाख्यानं च प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनौ व्यधितसर्गविवृद्धिकामः आविर्बभूवित तदालसदष्टबाहुः तस्मै वरन्ददि तताञ्च वधूमसिग्नीम् तस्यात्मजास्त्वयुतमीश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापम् भक्तोत्तमस्पृशिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरततस्य स विश्वरूपः त्वत्स्तोत्रवर्णितमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्गैरमुह्यदवशस्तव माययासौ
तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चन विधौ नृपतिं ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपति तां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोददाथ त्वद्भक्तमौलिरतसोऽपि च लक्षलक्षम् वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणन् तव सुन्दरीभिः सङ्गातिरेकरहितो ललितम् चचार अत्यन्तसङ्गविलयाय भवत्प्रनुन्नः नूनं सरूप्यगिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन् मयाभिषेपे निस्सम्भ्रमस्त्व यमयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् शत्रोरपि भ्रममपास्य गतः पदन्ते त्वत्सेवनेन दुतिरन्ध्रवधोद्यतापि तान् प्रत्युतेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्वत्वमवमां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रचेकेतूप्यपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।